मम विषयः दत्तः अस्ति जीवन्मुक्तिः इति। जीवन्मुक्तिः इति अयं विषयः वस्तुतः अद्वैत वेदांत संबंधी विषयः भवति। एतद् विषये बह्व्यः चर्चाः सन्ति ग्रन्थेषु। अहं प्रायः तादृशीश्चर्चाः याः दुरवगाहाः भवन्ति ताः विहाय सरलरीत्या अद्वैत सिद्धान्तरीत्या जीवन्मुक्ते स्वरूपं किं, तत्र प्रमाणं किं, श्रुतिः स्मृतिः, एतत् सर्वं यथामति निरूपयिष्यामि। अत्र जीवन्मुक्तिः इति विशिष्य एकं पदं किमर्थम् उच्यते? मुक्तिः, मोक्षः, कैवल्यम् इत्यादयः शब्दाः पर्यायतया अस्माभिः प्रयुज्यमानाः दृश्यन्ते। तत्र मोक्षः इति यदा उच्यते तदा स एव अर्थः, मोक्षपदार्थः आपादानं किञ्चित् अपेक्षते। कस्मात् मोक्षः? अयं मुक्तः, तर्हि कस्माच्चित् बन्धात् मुक्तः इति अवगम्यते। किमपि बन्धनं विवक्ष्यते तस्मात् अयं मुक्तो भवति। प्रायेण बन्धनस्य दुःखरूपत्वात् तस्मात् मुक्तिः सर्वेषाम् अपि इष्टा भवति। बन्ध विमोक्ष कामः यः भवति सः एव वेदान्तशास्त्रे अधिकारी निरूपितः अस्ति ग्रन्थेषु। सः एव मुमुक्षुः इति उच्यते। योगवासिष्ठरामायणे प्रारम्भे एव एकः श्लोकः अस्ति। यः श्लोकः वेदान्तशास्त्रे अधिकारिणं सरलरीत्या बोधयति। अहं बद्धः विमुक्तस्याम् इति यस्यास्ति निश्चयः नात्यन्तमज्ञः नो तज्ञः सोऽस्मिन् शास्त्रे अधिकारवान्। अहं बद्धः विमुक्तस्याम् इति यस्य अस्ति निश्चयः सः अस्मिन् शास्त्रे अधिकारवान्। कः अस्मिन् शास्त्रे अधिकृतो न भवति तदपि उच्यते नात्यन्तमज्ञः नोतज्ञः। पश्यन्तु, अस्मिन् श्लोके निरूपितः अधिकारी कीदृशो वर्तते? अहं बद्धः इति यः आत्मानं निश्चिनोति, यः आत्मनि बन्धं पश्यति, आत्मानं बद्धं पश्यति, अथ च बन्धनान् मुक्तो भवितुमिच्छति, विमुक्तस्याम् इति इच्छा यस्य वर्तते तस्यैव कृते उपाय प्रदर्शनार्थम् इदं शास्त्रम् आरब्धमस्ति। नाम सः भवति वेदान्तशास्त्रस्य मुख्यः अधिकारी। तस्यैव अधिकारिणः कृते अभीष्टं मोक्षं प्राप्तुं कः उपायः इत्यादि निरूप्यते अस्मिन् शास्त्रे। अथ च
यः आत्मानं बद्धं न पश्यति, मम बन्धः अस्ति इत्यपि न जानाति। वस्तुतः बद्धः भवेत्, बद्धोपि आत्मानं बद्धं नावगच्छति। तादृशः अत्यन्तमूढः यः भवति सः अपि अस्मिन् शास्त्रे अधिकृतो न भवति। च यः ज्ञः तत्त्वज्ञः वर्तते, यः बन्धात् विमुक्त एव वर्तते, तस्यापि कृते इदं शास्त्रं नावश्यकम्। अतः एतौ द्वौ अत्यन्तमज्ञः एवं ज्ञः तत्त्वज्ञः, एतौ द्वौ अस्मिन् शास्त्रे अधिकारिणौ न भवतः। तर्हि यः मध्यमः वर्तते, आत्मानं बद्धं पश्यति अथ च बन्धात् मोक्षम् इच्छति, सः मुमुक्षुः वेदान्तशास्त्रे अधिकारी इत्यवगतम्। इदानीं वयं पश्यामश्चेत् बहवः मुमुक्षवः न भवन्ति। शास्त्रदृष्ट्या बन्धात् यः मोक्षः परमपुरुषार्थो वर्ण्यते तस्मिन् विषये बहूनाम् इच्छा न दृश्यते। तस्य कारणं यदि वयम् एवं कल्पयामः, बहवः एतादृशं मोक्षरूपं फलमेव न जानन्ति। तादृशस्य मोक्षस्य परिचयाभावादेव तेषां तस्मिन् विषये कामना नोत्पद्यते इति वक्तुं शक्यते। अस्तु, कियत् पर्यन्तम् इदं साधु भवति अयं विचारः, परन्तु ये जानन्ति मोक्षस्वरूपं तेषाम् अपि कदाचित् इयं मोक्षेच्छा न जायते इत्यपि लोके उपलभामहे। तदा तत् किं कारणम्? तत्रापि काचन उपपत्तिः यदा अन्विष्यते, वयं पश्यामः एते तु मोक्षं शास्त्रानुसारेण अवगच्छन्ति, अयमस्ति मोक्षः, परन्तु तस्मिन् मोक्षे तेषाम् इच्छा कुतो न जायते इत्युक्ते तेषां रागः सांसारिकेषु अनेकेषु सुखेषु विशेषेण आसक्तो वर्तते। एवञ्च एतत् परित्यज्य ते मोक्ष प्राप्तुं न वाञ्छन्ति। एवमस्ति, शास्त्रकारैरपि निरूप्यते, सापवादाः यतः केचित् मोक्षस्वर्गावपि प्रति। कुमारलभट्टपादाः लिखन्ति, न चात्र अतीव कर्तव्यं दोषदृष्टिपरं मनः, दोषो हि अविद्यमानोऽपि तच्चित्तानां प्रकाशते, न तावदेव निर्दोषत्व एकवाक्यत्वं निर्दोषत्वैकवाक्यत्वं क्व वा लोकस्य दृश्यते। सर्वे जनाः एकं विषयं निर्दोषं स्वीकृतवन्तः इति एकः विषयः प्रदर्शयितुमेव न शक्यते। यतः सापवादाः यतः केचित् मोक्षस्वर्गावपि प्रति। येभिः प्राप्तो वा अप्राप्तो वा विषयो भवतु, परन्तु प्राप्ते विषये अप्राप्तेपि विषये एतेषाम् एवं भवति। तत्र किञ्चित् विचारणा चलति, विचारेण ते तत्र कञ्चन दोषं पश्यन्ति, गुणं वा पश्यन्ति। तत्र मोक्षः अथवा स्वर्गः इति यत् निरूप्यते शास्त्रेण, तस्मिन् विषयेपि सापवादाः केचन भवन्ति। सापवादाः इत्यस्य
तत्रापि दोषदर्शिनः भवन्ति, अत एव न वाञ्छन्ति। निर्दुष्टं भवति चेदपि इदानीम् अनुभूयमानं यत् सुखं यद्वर्तते, आगामि च यत् प्राप्तुं योग्यं परिलक्ष्यते, तत् परित्यज्य मोक्षं गन्तुं तेषां मनः नेच्छति इति स्थितिरस्ति। एवं स्थितेपि यदि वयं शास्त्रानुसारेण मोक्षस्य स्वरूपं पश्यामः तर्हि येषां जिज्ञासा भवति शास्त्रानुसारेण मोक्षस्य स्वरूपं किं वर्तते इति, तत्तु अवगम्यते चेत् तेषां जिज्ञासा शाम्यति। तथा च एकः अपरः विषयः अस्ति, जीवन्मुक्तेः अयं विशेषः। सर्वेपि अन्ये दार्शनिकाः मोक्षं शरीरपातात् उत्तरकाले एव निरूपयन्ति। एकविंशति दुःखध्वंसो मोक्षः इति यदा उच्यते, एकविंशति दुःखध्वंसस्तु शरीरपातात् प्राक् नास्ति आत्मनः। एवम् अन्येपि स्वकीयप्रक्रियानुसारेण वैकुण्ठलोके गमनं, शिवलोके गमनं, यत्र कुत्रापि गमनं, तत्र एतेषां स्वरूपाभिव्यक्तिर्भवति, स एव मोक्षः इति मोक्षपदार्थं ये निरूपयन्ति, तेषाम् अपि एतत् शरीरपातात् प्राक् मोक्षः नास्ति एव। यतः परलोकगमनार्थम् इदं यत् शरीरम् अस्मिन् लोके अस्ति, पार्थिवं पाञ्चभौतिकं वा, इदं तु त्यक्तव्यमेव भवति, ततः परमेव अग्रे गन्तुं शक्यते। तस्मात् तेषामपि जीवन्मुक्तेः अपेक्षा नास्ति, नैव सम्भवति इत्यपि उच्यताम्। एवमपि स्वीकर्तुं शक्यते, जीवन्मुक्तिर्न सम्भवति। परन्तु अद्वैतसिद्धान्ते एव इयमेका अवस्था तत्त्वज्ञानिनः स्वीक्रियते, यत् अयं निर्मुक्तबन्धः जीवन्नेव तिष्ठति, जीवन्नेव भवति, यावत् प्रारब्धभोगः न समाप्यते तावत् पर्यन्तम् अस्य जीवनं भवति। छान्दोग्य उपनिषदि षष्ठाध्याये एकं वाक्यं वर्तते, आचार्यवान् पुरुषो वेद। इदं यत् मोक्षसाधनीभूतम् आत्मतत्त्वज्ञानं वर्तते, तत्र इदं ज्ञानं कस्य भवति इत्युक्ते आचार्यवतः पुरुषस्य भवति। आचार्यवान् पुरुषो वेद। कः अर्थः? आचार्यरहितस्य अपि अन्यत् ज्ञानं सम्भाव्यते, इदं तु ज्ञानम् आचार्योपदेशे नैव सिद्ध्यति नान्यथा इति कृत्वा आचार्यवान् पुरुषो वेद इति अत्र उच्यते। यदा आचार्यवान् पुरुषः ज्ञातवान् इदम् आत्मतत्त्वं, ततः परम् अग्रे श्रुतिवाक्यं निरूपयति, तस्य तावदेव चिरं यावन्न विमोक्षे अथ संपत्स्ये। तस्य तत्त्वं ज्ञातवतः पुरुषस्य तावदेव चिरं, तावानेव विलम्बः, नाम अत्यल्पः अयं विलम्बः। एवकारेण अल्पत्वं प्रतीयते, अतिस्वल्पः विलम्बः भवति, न महान् विलम्बः। कस्य कृते? यावत् न विमोक्षे अथ संपत्स्ये, यावन्न विमोक्ष्यते अथ संपत्स्यते, यावन्न विमोक्ष्यते इति अस्ति। अत्र भाति तस्य विमोक्षः यावत् पर्यन्तं न भवति तावत् पर्यन्तं सः जीवति,
तस्य विलम्बो भवति। अथ संपत्स्ये, अत्र संपत्स्ये इत्युक्ते सत्सम्पत्तिः अत्र विवक्ष्यते। सत्सम्पत्ति शब्देन अत्र मोक्षः व्यवह्रियते। सत्सम्पत्तिः इति पदस्य सत्पदेन यत् परमात्मस्वरूपं प्रकृतं वर्तते तेन सह एकीभावः। एकीभावो नाम एकीभावः सर्वदा वर्तते। तर्हि नूतनः कोऽपि अभेदः आविर्भवति इति तु नास्ति, किन्तु तस्मात् परमात्मनः सकाशात् जीवात्मनः या इयं बुद्धिः वर्तते, अहं भिन्नोऽस्मि, अहं जीवोऽस्मि इति भावना या वर्तते, यद्वशात् जीवात्मा परमात्मा इति भेदव्यवहारः लौकिकः व्यवहारः सर्वोऽपि तादृश भेदबुद्धिः सर्वांशेन निवर्तते। यदा निवर्तते तदेव सत्सम्पत्तिः इति उच्यते। सत्सम्पत्तिः, सत्सम्पत्तिः अत्र मोक्षः। ब्रह्मैव सन् ब्रह्माप्येति। तर्हि एतादृश सत्सम्पत्तेः कृते कश्चन विलम्बो भवति। कस्सः विलम्बः, कस्मात् विलम्बः? अस्य प्रारब्ध कर्म भोगपर्यन्तः विलम्बः सोढव्यो भवति। प्रारब्ध कर्म भोगपर्यन्तम् अयं यः विलम्बः, सः विलम्बः किमर्थं स्वीकर्तव्यः? अत्र एवं वर्तते, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। ज्ञानं तत् अग्निरूपेण रूप्यते। तत्त्वज्ञानं यदा जातं तदा इदं तत्त्वज्ञानम् अस्य जिज्ञासोः पुरुषस्य प्राक्तनं यत् किमपि कर्म वर्तते सञ्चितं, तत् सञ्चितं सर्वमपि भस्मीकरोति। भस्मीकरोति इत्यस्य कोऽर्थः? भस्मसात् कुरुते इत्यस्य कोऽर्थः इत्युक्ते तदीयाम् उत्तरजन्म प्रापक शक्तिं विनाशयति। एवञ्च प्राचीनानि कर्माणि इतः परम् अग्रिम जन्म प्रापकाणि न भवन्ति। अयं तात्पर्यार्थः वर्तते। आगामीनि कर्माणि जीवन्मुक्ति अवस्थायां ज्ञानोत्तरं यानि कर्माणि क्रियन्ते, तानि कर्माणि न स्पृशन्ति एनं कर्तृभावेन। यतः कर्माणि कर्तारं बध्नन्ति, परन्तु अस्य कर्तृत्वभावः एव नास्ति इति कृत्वा तानि कर्माणि नैव स्पृशन्ति जीवन्मुक्तम्। तथा च एकं सूत्रमपि वर्तते, तदधिगमे उत्तरपूर्वाघयोः अश्लेष विनाशौ तद्व्यपदेशात्। तदधिगमे आत्मतत्वाधिगमे सति उत्तरपूर्वयोः अघयोः, उत्तरं नाम तत्त्वज्ञानस्य अनन्तरं पश्चात्, पूर्वम् इत्युक्ते तत्त्वज्ञानात् प्राक्, एवञ्च ज्ञानोत् प्राग्वा पश्चाद्वा यत्किमपि कर्म तेन कृतम् इति तस्य गतिः उच्यते। उत्तरस्य आश्लेषः पूर्वस्य विनाशः। उत्तरं यत् कर्म भवति तत्त्वज्ञानोत्तरं तु कर्मणः अयं कर्ता इत्येव आत्मानं न पश्यति। पूर्वं यत् कृतं तत्तु नश्यति। तर्हि इयमेका अवस्था। अस्याः अवस्थायाः प्रयोजनम् एकं वर्तते। आचार्यवान् पुरुषो वेद इति उक्तम्। आचार्यवान् पुरुषः इति किमर्थमुक्तम्? यस्मात् आचार्यः इदं तत्त्वं जानाति, सः जानाति चेत् उपदेष्टुं प्रभवति अन्यस्मै। तर्हि यस्य शिष्यस्य ईदृशः आचार्यो लभ्यते
सः स्वकीय आचार्यस्य उपदेशात् तत्त्वं ज्ञातुं प्रभवति। यदा तत्त्वज्ञाने सति अनन्तरक्षणे एव अस्य शरीरपातः, तदा न कोऽपि लोके आचार्यवान् भवितुं शक्ति। यतः यः जानाति स तु न उपदिशति, यः न जानाति सः कथं वदेत्। तथा च शिष्याचार्य परंपरया तत्त्वज्ञानस्य संरक्षणं न स्यात् इति कृत्वा श्रुत्या जीवन्मुक्ति अवस्था इति कश्चन कालः तस्य दीयते। ज्ञानिनः पुरुषस्य यस्याम् अवस्थायां सः लोकमपि पश्यति अथ च आत्मतत्त्वमपि अनुभवति, स्वयं विमुक्तः सन् व्यवहरति। एतद्विषये इयं या अवस्था वर्तते सा अवस्था जीवन्मुक्तिः इति शब्देन व्यवह्रियते। अत्र च श्रुतयः प्रमाणं भवन्ति। कठोपनिषदि विमुक्तश्च विमुच्यते इति वाक्यम् आयाति। अनुष्ठाय न शोचति विमुश्च विमुच्यते। अस्य कोऽर्थः? पूर्वमेव विशेषेण मुक्तः, पुनश्च मुक्तो भवति। मुक्तः मुक्त एव भवति। मुक्तः सन् विमुच्यते इत्यस्य कोऽर्थः? पूर्वं विमुक्तः इति शब्देन जीवन्मुक्तः इति अर्थः स्वीकर्तव्यः, पुनश्च विमुच्यते इति द्वितीयेन विदेहमुक्तिः विवक्षिता भवति। पूर्वमेव मुक्तः सन् पुनः मोक्षं प्राप्नोति। पूर्वं बन्धाद् विमुक्तः इदानीं देहपातो जायते, अयमेव विशेषः। अतएव जीवन्मुक्तः विदेहमुक्तः एवं रीत्या भेदः प्रतीयते, शास्त्रे व्यवह्रियते। जीवन्मुक्तस्य विदेहमुक्तस्य च आत्मस्वरूप भाने अथवा आनन्दस्य अनुभवे कोऽपि विशेषः नास्ति। जीवन्मुक्तोऽपि आत्मस्वरूपमेव आनन्दम् अनुभवति, विदेहमुक्तोऽपि तमेव आनन्दम् अनुभवति। अत्र कश्चन भेदः नास्ति। परन्तु जीवन्मुक्तता दशायां सः लोकमपि पश्यति, येन जिज्ञासूनां लोकानां ज्ञानपिपासां शमयति। सः उपदेशेन तेषां तत्त्वज्ञान कर्तुं शक्नोति। अयमेकः महान् अनुग्रहः श्रुत्या कृतः इत्येव वक्तव्यम्। एका श्रुतिः वर्तते मुण्डकोपनिषदि। या श्रुतिः एवं वदति, एतद् यो वेद निहितं गुहायां सः अविद्यानिधिं विकिरतीह सौम्य। एतत् यत् आत्मतत्त्वं वर्तते गुहायां निहितं, गुहायां निहितम् इति तु अत्यन्तं निगूढं, सर्वैः न अवगन्तुं शक्यं। तादृशम् एतद् बोधनार्थं, परमरहस्यम् इति बोधनार्थं गुहायां निहितम् इति उच्यते। तत् यः वेद सः अविद्या ग्रन्थिं विकिरति। कृविक्षेपे इति धातोः रूपं विनाशयति इति सः विवक्षितः। अविद्या ग्रन्थिः, ग्रन्थिः इति अस्माभिर्ज्ञायते। रज्जौ अस्माभिः ग्रन्थिः क्रियते द्वयोः रज्जोः मेलनार्थं। तर्हि एकं मिलितं भवति, दीर्घरज्जुः भवति मिलिता।
एवं रीत्या अत्र अविद्यायाः आत्मनश्च कश्चन सम्पर्कः वर्तते, सम्बन्धो वर्तते, सः ग्रन्थिशब्देन अत्र उच्यते। नाम अविद्यायाः आत्मनश्च यत् सम्बन्धः अस्ति सः सम्बन्धः अत्र ग्रन्थिशब्देन उच्यते। तं सम्बन्धं विनाशयति, अविद्याग्रन्थिं विनाशयति ज्ञानेन। ज्ञानेन अज्ञानं नष्टं भवति इति अस्माकं प्रसिद्धमस्ति। विद्यया अविद्या नष्टा भवति इति तु प्रसिद्धमस्ति। गीतायां भगवता उच्यते, तेषामेव आनुकम्पर्थम् अहम् अज्ञानजं तमः नशयात्मभावस्थः ज्ञानदीपेन भास्वता। एवञ्च तत्त्वज्ञानरूपः प्रदीपः अज्ञानम् अंधकारं विनाशयति। अयमेव अर्थः तत्रापि उक्तः अस्ति। तर्हि इदानीं ज्ञानेन अज्ञाननाशः वर्ण्यते। ज्ञानञ्च मोक्षस्य साधनं वर्ण्यते। ज्ञानादेव तु कैवल्यम्। तर्हि ज्ञानमेव मोक्षसाधनं। तर्हि अस्माभिः एवं कल्पयितुं शक्यते, इदं यद् अज्ञानमस्ति आत्मविषये तद् अज्ञानमेव अस्माकं बन्धः। ज्ञानेन तस्य अज्ञानस्य या निवृत्तिः स एव मोक्षः। वार्तिककारैः सुरेश्वराचार्यैः इदं निरूपितम्। अविद्यास्तमयो मोक्षः सा च बन्ध उदाहृतः। अविद्या अविद्यायाः निवृत्तिरेव मोक्षः, ज्ञानेन निवृत्तिरेव मोक्षः इति सुरेश्वराचार्यपादैः अस्मिन् वार्तिके निरूपितमस्ति। तर्हि एतेषां वचनानां वयं यदा परिशीलनं कुर्मः तदा एकः एव विषयः सर्वेषु एतेषु प्रत्यभिज्ञायते। पुनश्च भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परापरे इत्यपि एकः मन्त्रः वर्तते मुण्डकोपनिषदि। तत्र सः उच्यते, एकं त्वम् आत्मतत्त्वमस्ति, तत् परञ्च अवरञ्च परावरम्। लोके यत् निकृष्टं भाति अवरं, यच्च उत्कृष्टं भाति परम्, उभयम् अपि तदेव। तदेकं तत्त्वं सर्वात्मकं वर्तते। ईदृशम् आत्मतत्त्वं यदा दृष्टं भवति, श्रवण मनन निदिध्यासन रूपसाधनैः आत्मा वा अरे द्रष्टव्यः इति श्रुत्या आत्मनो दर्शनं भवति इति निरूप्यते। तस्मिन् दृष्टे सति किं भवति? भिद्यते हृदयग्रन्थिः। पश्यन्तु, पूर्वम् अविद्याग्रन्थिः इति आसीत्, इदानीं हृदयग्रन्थिः इति उच्यते। हृदयग्रन्थिर्भिद्यते, स्वयमेव भिन्नं भवति, नष्टं भवति। अत्र हृदयग्रन्थिः पूर्वविद्याग्रन्थिः, अनयोः कः भेदः? तत्र भाष्यकारादयः एवं निरूपयन्ति, अविद्याग्रन्थिः इति तु कारणमुच्यते। आत्मनः अविद्या सह यः सम्बन्धः सः भवति कारणं। तेन जायमानः भवति ग्रन्थिः अविद्याग्रन्थिः, हृदयग्रन्थिः। हृदयग्रन्थिर्नाम हृदयम् इति मनः अथवा अंतःकरणम् उच्यते। अंतःकरणेन सह अस्य आत्मनः तादात्म्यभावः, तादात्म्येन कश्चित् सम्बन्धः, सः ग्रन्थिः उच्यते। हृदयग्रन्थिः इति तु इदानीम् उपमानं स्वीकुर्मः। इदानीम् अस्माकं कार्यकरणसङ्घातः इति यद् उच्यते,
तमिदं शरीरं स्थूलं शरीरं एतदन्तः एकं सूक्ष्मशरीरं यत्र 17 अवयवाः सन्ति। पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, पंच वायवः प्राणापान व्यान उदान समानाः पंच वायवः एवं मनः बुद्धिः इति एतद्द्वयम् आहत्य 17 संख्यासम्पन्ना। एतेषां समूहः भवति सूक्ष्मं शरीरम्। इदं च सूक्ष्मं शरीरं स्थूलात् अस्मात् शरीरात् मरणकाले क्रामति, पुनश्च नूतनं स्थूलं शरीरं प्रविशति। यदा नूतनं स्थूलं शरीरं प्रविश्य तत्र कार्यं कर्तुं प्रारभते, स्वकीयं कार्यं दर्शनं श्रवणम् इत्यादिकं मनः स्वकीयं कार्यं, प्रथमतः प्राणः स्वकार्यं करोति, अनन्तरं क्रमेण अन्यान्यपि प्राणी कार्यं कुर्वन्ति। तदा तद्भवति तस्य तस्मिन् शरीरे पुनः आत्मभावः, तादात्म्यसम्बन्धः। तदानीं अस्माभिः इदं न पश्यते यत् अहम् अन्योऽस्मि, इदं भवति मम शरीरम् अन्यत् इत्येवम् अस्माकं भावना न भवति। कदाचित् वाचा वदामश्चेदपि वस्तुतः दृढा आंतर भावना एवं भवति यत् शरीरेण यत् कृतं तद् मयैव कृतम्, इन्द्रियाणि यत् कार्यं कुर्वन्ति तदपि सर्वं तानि कार्याण्यपि मत्कृतान्येव। एवं रीत्या शरीरेण इन्द्रियादिभिश्च अयं तादात्म्यभावम् आपन्नः भवति। अत एव अहं मनुष्यः इति वदति। अहम् इति शरीरं निर्दिशति चेत् मनुष्यः इति सम्यगेव। यथा चार्वाकः वदति शरीरमेव आत्मा इति, तस्मिन् पक्षे तु अहं मनुष्यः इति इयं प्रतीतिः समीचीना एव भवति। किन्तु ये वादिनः शरीरात् भिन्नं जीवात्मानं स्वीकुर्वन्ति तेषां सर्वेषाम् अपि अहं मनुष्यः इति या प्रतीतिरस्ति, इयं प्रतीतिः मुख्यमनुष्यत्वं न अवगाहते, भ्रान्तिः इति वक्तव्यं स्यात्। भ्रान्तिर्भवेत्। केचन गौण्या एवं प्रयोगः क्रियते, वस्तुतः इयं प्रतीतिर्नास्ति इति वदन्ति। तत्तु अस्माकं स्वरसः यः अनुभवः वर्तते तद् विरुद्धम् इत्येव भाति। अस्माकं तु शरीरादिषु तथा भावना वर्तते यत्र आत्मभावनैव वर्तते। शरीरादिषु पृथक् भावना तु नास्ति, लोकव्यवहारे तथैव भाति। तर्हि अयं सर्वोऽपि आत्मनः यः अनात्मना सह तादात्म्यभावः वर्तते सः एव ग्रन्थिशब्देन अत्र विवक्ष्यते। सः ग्रन्थिः वेदान्तसिद्धान्ते इयम् आत्मभावना यदा आत्मनः विवेचनं क्रियते श्रुत्यनुसारेण युक्तिभिः, तदा आत्मानं पृथक् अनुभवतः एतादृशग्रन्थिः स्वयमेव नश्यति। यस्मात् अविद्यानिर्मिताः ग्रन्थयः तस्मात् विद्यया अविद्यायां निवृत्तायां न स्थातुं प्रभवन्ति ग्रन्थयः। अतएव अविद्याग्रन्थीनां हृदयग्रन्थीनां भेदनमुच्यते तत्त्वज्ञानेन इति। तर्हि प्रकृते अज्ञानस्य ज्ञान बन्धत्वम्, अज्ञान निवृत्तेश्च मोक्षत्वं, ज्ञानेन ज्ञानस्य कार्यभूताः ग्रन्थयः भिद्यन्ते, तर्हि यस्य पुरुषस्य तत्त्वज्ञानं जातं तस्य तु बन्धः नास्त्येव। अविद्या कार्यरूपः हृदयग्रन्थ्यादिरूपः बन्धुः अपि तस्य न भवितुमर्हति, तथा कारणभूतः अविद्याग्रन्थिरपि तस्य नास्ति।
एतावता सः कः भवति? सः मुक्तः एव। यतः बन्धात् मोक्षे सति किञ्चित् कालानन्तरं सः मुक्तो भवति इति न इष्यते। कारागृहादौ बद्धः पुरुषः यदा तस्य पादबन्धनादिभ्यः उन्मुच्यते तदा तत्क्षणे एव सः मुक्तो भवति। कारागृहे निवसन्नपि पश्यन्तु, कारागृहे दण्डार्थं यः बद्धः अस्ति, चौर्यादिकं किमपि कृतवान् अकृत्यं, तस्य दण्डनार्थं यः शृङ्खलया बद्धो वर्तते स तु शृङ्खलातः मुक्तोपि तस्याम् अवस्थायां बद्धः एव। यश्च कारागृहस्य निरीक्षकरूपेण कारागृहे अन्तः प्रविश्य सर्वं कार्यं करोति, पश्यति, निरीक्षणं करोति, स तु कारागृहे विद्यमानोऽपि न बद्धः। एतावता इदम् अनेन दृष्टान्तेन मया प्रतिपादयितुमिष्टं यत् कारागृहे विद्यमानता मात्रेण कश्चित् बद्धः इति न, किन्तु सः बद्धत्व प्रयोजकं तस्य अन्येव किञ्चित् वक्तव्यं। यद् बलात् सः शृङ्खलाबन्धनरहितोऽपि बद्धः इत्येव उच्यते, शृङ्खलाबन्धाभावेऽपि सः बद्धः भवति, शृङ्खलायां सत्यामपि बद्धो भवति, अथ च कारागृहे स्थितो कश्चित् न बद्धो भवति। एतद् यदि विचार्यते तर्हि अस्मिन्नेव शरीरे जीवन्नपि यदा अविद्याग्रन्थितः मुक्तः वर्तते, अविद्यातः मुक्तः, देहादि आत्मभाव रूपबन्धाद् विमुक्तः, सः मुक्त एव। सः जीवति न जीवति इति अस्माभिः न परिशीलनीयम्। जीवनेपि जीवन्नेव सः मुक्तो भवितुमर्हति, मरणोत्तरमेव मुक्तो भवति इत्येतत् नास्ति। यः आत्मानं देहादिभ्यः मुक्तं पश्यति सः इहैव मुक्तः भवति इति कृत्वा जीवन्मुक्तः इति उच्यते। तर्हि अस्य यः वर्तते चरित्रं तद्विषये श्रुतौ स्मृतौ अन्यत्र च बहुधा निरूपणं दृश्यते। बृहदारण्यकोपनिषदि एवमेव एकस्य जीवन्मुक्तस्य निरूपणावसरे तस्य कृते एकः शब्दः प्रयुक्तः अस्ति, ब्राह्मणः इति। ब्राह्मणः इत्यस्य जात्या ब्राह्मण इति अस्य नार्थः, किन्तु ब्रह्मवेद सः ब्राह्मणः। तत्र एवं श्रुतिः वर्तते, तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य बाल्येन तिष्ठासेत्, बाल्यञ्च पाण्डित्यञ्च निर्विद्य अथमिः, अमौनञ्च मौनञ्च निर्विद्य अथ ब्राह्मणः। एतानि वाक्यानि बृहदारण्यकोपनिषदि वर्तन्ते। अत्र पाण्डित्यम् इत्यनेन वेदान्तश्रवणं विवक्षितं, वेदान्तश्रवणेन ज्ञानं प्राप्तव्यं, पुनः बाल्यम् इत्यनेन श्रुतस्य अर्थस्य मननं विवक्षितं, मननं च कर्तव्यं, तदनन्तरं मौनम् इति शब्देन निदिध्यासनमुच्यते, तदेकाकारवृत्तिः ब्रह्म संस्था इति गीतायाम् उच्यते। तादृश ब्रह्म संस्थायां सत्यां भवति ब्राह्मणः। नाम यस्य ब्रह्म साक्षात्कारो जातः, ब्रह्मदर्शनं जातम्, आत्मदर्शनं, सः भवति अत्र ब्राह्मणशब्देन निरूपितः। इदानीं तदुपरि एकः प्रश्नः उत्थापितः, स ब्राह्मणः केन स्यात्, केन आचरणेन स्यात् इति प्रष्टुः अभिप्रायः। नाम स ब्राह्मणः किं कुर्यात्, तदीय व्यवहारः कीदृशो भवेत्। साक्षात् एवमेव प्रश्नः भगवद्गीतायां द्वितीयाध्याये अर्जुनेन भगवन्तं प्रति कृतः अस्ति।
तत्र शब्दान्तरं प्रयुक्तं स्थितप्रज्ञः इति। स्थितप्रज्ञस्य का भाषा, समाधिस्थस्य केशव, स्थितधीः किं प्रभाषेत, किमासीत् व्रजेत किम्। प्रश्न एवं वर्तते, जीवन्मुक्तस्य द्वेधा अवस्था संभवति। कदाचित् सः केवलम् आत्मनिष्ठः व्यवहारपराङ्मुखः समाधिस्थः भवति, कदाचित् अस्मदादिभिः सह व्यवहारमपि कर्तुं शक्नोति। तदा ज्ञानात् प्राक्तनः यः तस्य व्यवहारः तदपेक्षया कीदृशो विशेषः भवति। जीवन्मुक्तः इति कः उच्यते, नाम तस्य किं लक्षणमस्ति, सः कथं व्यवहरति। समाधिनिष्ठायां स्थितस्तु न व्यवहरति, परन्तु यदा सः व्युत्थितः वर्तते, व्युत्थानदशायां तु लोकेन सह व्यवहर्तुमपि शक्नोति। तस्यां दशायाम् अपि तदीयव्यवहारे को विशेषः भवति, इदमत्र प्रष्टव्यं वर्तते अर्जुनस्य। समाधानं तु अनेकैः श्लोकैः भगवान् तत्र ददाति। भगवान् उवाच, परजहाति यदा कामान् सर्वान् पार्थ मनोगतान्, आत्मन्येव आत्मना तुष्टः स्थितप्रज्ञः तदा उच्यते। इदं तु तस्य लक्षणं। प्रजहाति यदा कामान्, मनोगतान्, कामाः सर्वेपि मन्यन्ते न आत्मनि। आत्मधर्माः कामाः इति निरूपयति तार्किकाः, परन्तु वेदान्तशास्त्रे तस्य मनोधर्मत्वम् इष्टं। मनसा सह आत्मनः तादात्म्याध्यासात्, तादात्म्यभावना वर्तते इति कृत्वा आत्मनि मनोधर्माः एव कामाः भान्ति, अहमिच्छामि इत्यादि रूपेण। अतएव मनोगतान् कामान् यदा सर्वांशेन जहाति। यदा आत्मानं पश्यति तदा न कोऽपि कामः तत्र अवशिष्टो भवति। यदि इच्छा विषयः न लभ्यते तर्हि सः कथं सन्तो भवति। लोके तु अभीष्टः विषयः लब्धश्चेत् लब्धा सन्तुष्टः भवति। अस्य कथं सन्तोषः, आत्मन्येव आत्मना तुष्टः। अस्य यः सन्तोषः अस्ति सः परेण हेतुना न लब्धव्यः अस्ति। आत्मन्येव आत्मना तुष्ट इति, आत्मन्येव आत्मना एव इति पदद्वयेन एतदीयस्य सन्तोषस्य हेतुः बहिः अन्यः नास्ति इत्येतत् प्रतिपाद्यते। ये आत्मज्ञानिनः न भवन्ति तेषाम् आनन्दस्य कृते, तेषां यत् सौख्यं सुखं वर्तते तस्य कृते साधनम् अपेक्षते अन्यत्। साधने सति सुखिनः, साधनाभावे न सुखिनः। परन्तु अयं तथा नास्ति। अस्य तु आनन्दः बाह्यं अपेक्षते, यथा स्वरूपानन्दः अस्ति, तमेव आनन्दं सर्वदा अनुभवन् अयं स्थितप्रज्ञो वर्तते। जीवन्मुक्तस्य इदं निरूपणं। जीवन्मुक्तः कथं तिष्ठति, स्वात्मानम् आनन्दात्मकम् अनुभवन् तिष्ठति। समाधिकालेपि तथा, व्युत्थानकालेपि तथा। अयम् एको विशेषः। बहूनाम् अत्र शङ्का भवति, समाधिकाले सः तथा तिष्ठेत्, यदा सः समाधेः उत्थितः सन् व्यवहरति अस्माभिः सह, तदा तु तथा अस्मदादिवदेव वर्तते। तदा सः आत्मन्येवात्मना तुष्टः कथं भवति। तदग्रे भगवता निरूप्यते। तदापि सः आत्मन्येव आत्मना तुष्टः। आत्मन्येव आत्मना तुष्टः प्रजहाति यदा कामान् विगतकामः इति यत् स्वरूपमुक्तम्, इदं न केवलं समाधिकाले आत्मनः, किन्तु सर्वदा सार्वधिकम् इदम्। अत एव अग्रे निरूप्यते, दुःखेषु अनुद्विग्नमनाः, सुखेषु विगतस्पृहः, वीतरागभयक्रोधः स्थितधीः मुनिरुच्यते। अग्रिमश्लोके वर्तते,
यदा किञ्चित् दुःखम् अतीव कष्टं प्राप्नोति तदा वयं तु अत्यन्तं व्याकुलाः भवामः, परन्तु तस्य मनः उद्विग्नं न भवति। दुःखेषु अनुद्विग्नमनाः। अत्र पश्यन्तु, अनुद्विग्नं मनः यस्य, आत्मा तु कदापि उद्विग्नः न भवति, मनः उद्विग्नं भवति। अस्य तत्त्वज्ञानिनः मनः अपि उद्विग्नं न भवति। अस्मदादीनाम् अज्ञानान्तु मनः उद्विग्नं भवति दुःखं यदा प्राप्तं भवति, परन्तु अस्य जीवन्मुक्तस्य मनः उद्विग्नं न भवति। कारणं किम्? मनोगताः कामाः तस्य न सन्ति। दुःखेषु प्राप्तेषु अस्मदीयं मनः किमर्थम् उद्विग्नं भवति? दुःखं प्राप्तमिति कृत्वा उद्विग्नं भवति इति न, किन्तु मम इदम् इष्टं न सिद्ध्यति, मम कामः भग्नः इति कृत्वा उद्विग्नं भवति। तत् कथं ज्ञायते? तदपि निरूपितमस्ति शास्त्रकारैः। अत एव महत् किञ्चित् कार्यं साधयितुं प्रवृत्तः पुरुषः तस्मिन् कार्ये साधनीये मध्ये बहु कष्टं सहते, बहु कष्टं सोढ्वापि महता प्रयत्नेन कार्यं साधयति। अस्माभिः प्रष्टव्यम्, अयम् एतावत् कष्टं सोढ्वा इदं कार्यं किमर्थं करोति? त्यजतु, किमर्थं कष्टम् अनुभवति? सः पश्यति अनेन साधनेन मम महत् किमपि कार्यं सिद्ध्यति, मया साधनीयं साध्यं सिद्ध्यति, तस्य महती अस्य इच्छा वर्तते। सा इच्छा स्वकीय विषये प्राप्तव्ये यावदपि कष्टम् अनेन अनुभूयते तत् सर्वमपि दुःखं तिरस्करोति। अतएव कष्टे प्राप्तेपि अनुद्विग्नः सन् सः प्रवर्तते एव अग्रे स्वकीयं लक्ष्यं साधयितुं। तत्र कष्टानि तथा तीव्रतया न परिगण्यन्ते तेन। यदा तस्य अतिशयितः रागः इच्छाविशेषः वर्तते स्वलक्ष्ये। अनेन इदं ज्ञातुं शक्यते, दुःखेषु प्राप्तेषु सत्सु मनसः ये रागाः सन्ति, कामाः सन्ति, तद्वशादेव उद्विग्नता। मम इदम् इष्टं कामितं भग्नं भवति अनेन इति तस्य महती चिन्ता जायते, अतएव उद्विग्नं भवति। जीवन्मुक्तस्य तु मनसि कामाः नोत्पद्यन्ते, न सन्त्येव कामाः, अतएव तस्य उद्विग्नता नास्ति दुःखेषु प्राप्तेषु। दुःखेषु अनुद्विग्नमनाः, सुखेषु विगतस्पृहः, वीतरागक्रोधः। रागः नास्ति, भयं नास्ति, क्रोधोऽपि नास्ति। एतत् सर्वमपि कामस्य कार्यं वर्तते। अतः कामे एकस्मिन् निवृत्ते सति एतादृशी अवस्था सम्पद्यते मनसः, सः स्थितप्रज्ञः इति उच्यते। यत्र कामाः न सन्ति तत्र रागो नास्ति, भयं नास्ति, क्रोधो नास्ति, दुःखं नास्ति। यः सर्वत्र अनभिस्नेहः तत्तत् प्राप्य शुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता इत्यादि जीवन्मुक्तस्य एका चर्या तत्र वर्णिता वर्तते। तत्र इदमपि एकं उक्तमस्ति, यस्मात् नोद्विजते लोकः, लोकान् नोद्विजते च यः, हर्षामर्ष भयोद्वेगैः मुक्तः यः स च मे प्रियः। जीवन्मुक्तं दृष्ट्वा तेन सह व्यवहरन्तः स्वयमपि शान्तिम् अनुभवन्ति जनाः, न उद्विग्नाः भवन्ति। जीवन्मुक्तोऽपि एतेषां सम्पर्कवशात् उद्विग्नः कदापि न भवति।
यतः उद्विग्नतायाः हेतुस्तस्य सकाशे नास्ति रागः। एवञ्च एतादृशा स्थितिरस्ति वर्ण्यते भगवद्गीतायां, सा स्थितिः भवति जीवन्मुक्तस्य। एतत् विषये एव बृहदारण्यकोपनिषदि प्रश्नः स ब्राह्मणः केन स्यात्, केन आचरणेन भवेत्। उत्तरमुच्यते येन स्यात्। अयं जीवन्मुक्तः एवमेव भवेत् इति कोऽपि कर्तुं न शक्यते। यतः कदाचित् अस्मदादिवत् सः व्यवहारं कुर्वन् उपलभ्येत, कदाचित् ब्रह्मनिष्ठायां समाधौ स्थितः उपलभ्येत, कदाचित् व्यवहार अनुचितमपि किञ्चित् कुर्वाणः उपलभ्येत, न वक्तुं शक्यते इत्थमेव स्यात्। तत्र भाष्यकारैः इदं निरूपितम्, एवं कथनेन, एवं कथयन्त्या श्रुतेः जीवन्मुक्तस्य आचरणविषये आदरो न इति न मन्तव्यम्। जीवन्मुक्तस्तु स्वयं स्वस्य मुक्तत्वेपि स्वस्य कृते अभावेपि अन्येषां लोकानाम् अनुग्रहाय सम्यगेव आचरति। तत् भगवद्गीतायाम् उच्यते लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। जीवन्मुक्ताः जनकादयः सर्वदा शुभम् आचरितः, न कदापि अशुभम्। अशुभाचरणेनापि तेषां कोऽपि क्लेशः नास्ति। यतः ज्ञानाग्निः, ज्ञानं तथा पवित्रं वर्तते यत् एकमपि दोषम् आत्मनि न सहते, नाम दोषसम्बन्धः सहते, विनाशयति। अतः हानिः कापि नास्ति चेदपि तेषां या चर्या वर्तते सा चर्या शुभा चर्या भवति। किं कारणं? जीवन्मुक्तस्य या चर्या, नाम तदीयत् देहादिकं यथा चेष्टते, सा चेष्टा जीवन्मुक्तस्य प्रयत्नवशात् अथवा संकल्पवशात् भवति इति न, किन्तु इतः प्राक् यथा अस्य अभ्यासो जातः अस्ति, यादृशः संस्कारः जातः, इदं करणीयं तत् करणीयम् इति, तादृशसंस्कारानुरूपं शरीरेन्द्रियादिकं कार्यं करोति। जीवन्मुक्तस्य तु प्राक्तनाः संस्काराः शुभाः एव सन्ति इति कृत्वा शुभेष्वेव कर्मसु ते संस्काराः देहेन्द्रियादिसङ्घातं प्रवर्तयन्ति। शुभसंस्कारः यदि स्यात् तर्हि ज्ञानस्यैव प्रतिबन्धः तेन स्यात्। ज्ञानं न उत्पद्येत, तस्मात् तत्त्वज्ञानं यतः नाविरतो दुश्चरितात् नाशान्तो नासमाहितः नाशान्तमानसो वापि प्रज्ञानेनैनम् आप्नुयात् इति जीवन्मुक्तविषये, जीवन्मुक्तिः न ज्ञानविषये उच्यते श्रुत्या। दुश्चरितात् यः अविरतः वर्तते, नाम विरतो न जातः, दुश्चरितम् आचरति, तस्य अत्र ज्ञानं नोत्पद्यते। इदं ज्ञानं नोत्पद्यते इति वदति सा कठश्रुतिः। तथा च ईदृशः यः जीवन्मुक्तः अस्ति तस्य स्थितिः अस्माभिः बहुधा शास्त्रेषु वर्ण्यमाना उपलभ्यते। एकं पश्यन्तु, गीतायां श्लोकं, या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। श्लोकार्थ कथनम् अतीव कठिनं वर्तते। अन्येषां भूतानां या निशा, तस्यां निशायां सर्वे जनाः सुप्ताः सन्ति, अयं तु संयमी जीवन्मुक्तः जागर्ति न निद्राति। यदा अयं निद्राति, या यस्यां जागृति भूतानि, तदा तु अन्यानि भूतानि, अन्ये प्राणिनः निद्रां त्यक्त्वा
भवन्ति, स्वकार्यं कुर्वन्ति, व्यवहरन्ति। एवम् अस्य वाक्यस्य अर्थः नास्ति यत् रात्रिकाले सः जागर्ति, दिवाकाले स्वापं करोति, एवं तस्य अर्थः नास्ति। किन्तु अत्र कीदृशः प्रयोगः वर्तते यत् तत्त्वं ज्ञातव्यं भवति, यस्य अज्ञानेन अयम् अज्ञः सुप्तः इति उच्यते, अनादिमायया सुप्तः इति उच्यते। तत्त्वं जानाति चेत् सः जागर्ति, तन्न जाना तस्य अज्ञानावस्था, अज्ञानं यदस्ति तदेव स्वापः। प्रकृते जीवन्मुक्तेन यादृशम् आत्मतत्त्वम् अनुभूयते तदात्मतत्त्वम् अन्यथैव अनुभूयते अन्यैः इति कृत्वा ते तस्मिन् विषये अज्ञाः, अतः स्वापमेव अनुभवन्ति। तेषां कृते सा निशा इव, न जानन्ति कृत्वा। अथ च तत् तत्त्वं यद् एभिः न ज्ञायते तस्मिन् विषये तु सः जागर्ति जीवन्मुक्तः। पुनश्च यस्यां जाग्रति भूतानि प्राणिनः जागरणावस्थां प्राप्य सर्वं कार्यं कुर्वन्ति, व्यवहरन्ति सम्यक्, इयं या अवस्था सा अवस्था तस्य नास्ति। तदेव सः अस्मिन् विषये सुप्तः, व्यवहारं करोति, कुर्वन्नपि सुप्तः, कुर्वन्नपि नैव किञ्चित् करोति सः, नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् गुणा गुणेषु वर्तन्ते। यः जीवन्मुक्तः सः एवं पश्यति, गुणाः सत्त्वरजस्तमो गुणाः येषां परिणामः अयं संघातः वर्तते, कार्यकरणसंघातः, एतत् कार्यं करोति, स्वकीयं कार्यं करोति। अहं किं करोमि, अहं न किमपि करोमि, नाम आत्मानम् अकर्तारं पश्यति, शरीरेन्द्रियकलापञ्च तत्तत् कार्येषु प्रवृत्तं पश्यति। अतः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। तथा च अयम् आत्मानं निष्क्रियं पश्यति, अकर्तारं पश्यति। अत एव अयं तं व्यवहारम् आत्मनि पश्यति सुप्तः इति उच्यते। यस्यां जागृति भूतानि, भूतानां यस्याम् अवस्थायां जागरणं, तज्जागरणम् अस्य नास्ति। यतः व्यवहरन्नपि वयम् आत्मनि विषये ईदृशं जागरणम् अन्येषां भूतानां स्थितं जागरणं न पश्यति इति कृत्वा सुप्तः इति उच्यते। तथा च ज्ञानिनः अज्ञानिनश्च व्यवहारे भेदः ईदृशः भवेत् यत् असङ्गेन कृतः व्यवहारः भवेत्, रागद्वेषपूर्वकः व्यवहारः एकतः भवेत्, एव एतादृशः भेदः भवेत्। किन्तु व्यवहारे तु विप्लवः कोऽपि अन्यः न भवितुमर्हति। यथा अयम् अज्ञः चक्षुषा पश्यति, जीवन्मुक्तस्तु श्रोत्रेण पश्यति, अयं चक्षुषा रसं गृह्णाति, एतादृशं वैपरीत्यं तु भवितुं नार्हति। अत एव यादृशो व्यवहारः अस्मदादीनां तादृश एव व्यवहारः जीवन्मुक्तानामपि, परन्तु तेषां व्यवहारः असङ्गभावपुरःसरः वर्तते, अयमेव भेदः। अत एव ते जीवन्मुक्ताः शिष्यान् पाठयितुं शक्नुवन्ति। ज्ञान संरक्षणं, तत्त्वज्ञानस्य संरक्षणम् इत्थं भवति। अग्रे गुरुशिष्य परम्परायाः अविच्छेदो लभ्यते। एवं ते जीवन्मुक्ताः यत्र भवन्ति तस्मिन् देशे तदीयदर्शनेन अर्चनेन अन्येषां सर्वेषाम् अपि किं भवति, मुण्डकोपनिषदि उच्यते, तस्मात् आत्मज्ञं ह्यर्चयेत् भूतिकामः। यद्यत् यं यं लोकं मनसा संविभाति विशुद्धसत्त्वः कामयते यांश्च कामान् तन्तं लोकं जयते तांश्च कामान् तस्मात् आत्मज्ञं ह्यर्चयेत् भूतिकामः। नाम अन्येषां सर्वेषामपि सन्मार्गालोकनं भवति। च सन्मार्गे प्रवृत्तिः, कृतार्थता, ज्ञानम् एतत् सर्वं भवति इति कृत्वा
जीवन्मुक्ति विषये विशिष्य अद्वैतवेदान्ते निरूपणम् उपलभ्यते। योगवासिष्ठः रामायणमिति एकः ग्रन्थः अस्ति, वाल्मीकिप्रणीतः इत्येव उच्यते। तस्य यदि तात्पर्यं पश्यामः तर्हि तत्र श्रीरामचन्द्रस्य जीवन्मुक्तस्यैव सतः राज्यपरिपालनं वर्णितम्। तत्र इदमपि वर्तते, त्वं जीवन्मुक्तः सन् संसारे व्यवहर, राज्यपरिपालनादि स्वधरिपालय इत्येवं वसिष्ठेन सः बोधितः। तस्मिन् विषये इतोपि बहु विस्तारः वर्तते। समग्रः ग्रन्थः तु जीवन्मुक्तौ एव तात्पर्यवान् वर्तते इति वयम् अवगच्छामः।